पंचावृत्तिरूपका मातृका मंडलाध्यक्षावस्तुंसिने मनोमाया उद्रूपा सिद्धसाक्षिणे साराहं साक्षरध्वज आयुधा सर्वायु समन्विता ओंकार रूपा पूर्णात्मने अंगारास्यात्मंतरा वैष्णवा निरंतरा विष्णु भक्तिदा चक्रराज स्वामिने नमः ओम चित्तां वसुतां वसुधारिणे नमामि कमलाकान्तां कामाक्षी रोधसंभवां अनुग्रहप्रदां तुल्यं मनगां हरिवल्लभां शोकामृतां दीप्तां लोकसौरविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालान्तरां देवीं पद्मिनीं पद्मगञ्जिनीं कुण्डगन्तां सुप्रसन्नां प्रसादां मुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रकोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरां सुशीतलां आह्लादरणीं पुष्टिं दिवां जगैं नद्यां विमलां विश्वजननीं पुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करणीं शान्तां सुखामाल्याम्बरां श्रियं विल्पनलयां वरलोकां यशस्विनीं वसुन्धरां कामरणीं हेममालिनीं दरदां सिद्धिं शयनदोम्यसुभप्रदां हिरण्यप्राकारां सर्वधनयां जयां मङ्गलां विष्णुवक्षस्थलस्थितां विष्णुपत्नी प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यत्वं श्रीं देवीं सर्वोपद्रववारिणीं नमदुर्गमहाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमायोगनेश्वरीं सर्वकार्यजयप्रदे नमः विजयवल्लिदेव्यै नमः वेदोक्तं मन्त्रपुष्पाञ्जलिं समर्पयामि।